दिवाकर महाभाग जी स्वामी चरण प्रणम्यन्ते। वर्तते ग्रन्थः वर्तते भवतां पार्श्वे? लक्ष्मीतन्त्रं वर्तते। श्रीकण्ठभाष्यं श्रीकण्ठभाष्यं नास्ति। ओहो, और ये किं नामधेय? लक्ष्मीतन्त्रं। लक्ष्मीतन्त्रं। चलो अद्य लक्ष्मीतन्त्रं किञ्चित् लक्ष्मीतन्त्रम् अध्येष्यामः, तदनन्तरं श्रीकण्ठभाष्यम्। अद्य नागता इमे महानुभावः। नागतः व्यापृतः भविष्यति। योगतन्त्रागम परानन्दमण्डली इत्यस्मिन् भवतां पार्श्वे मोबाइल भविष्यति? मोबाइल अस्ति। मोबाइल वर्तते। तत्र योगतन्त्रागम इत्यस्मिन् मया PDF वर्तते, परन्तु PDF वर्तते। PDF वर्तते, परन्तु अस्मिन् पाठसमये सम्यक् प्रकारेण न दृश्यते। अच्छा। मोबाइल यन्त्रे। ओम विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन् आत्मनि मायया बहिर्बोधभूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये। प्रथमाध्यायस्य प्रथमपादस्य प्रथमसूत्रस्य तत्र व्याख्यानं चलति। जी। ब्रह्मबोधं प्रति धर्मस्य साधनत्वे तमेदं वेदानुवच। अच्छा, ये ब्रह्मविचारोपयुक्तत्वाच्च धर्मविचारानन्तरं ब्रह्मविचारः साधनं विना साध्या निष्पत्ति। तत्र साध्यः ब्रह्मविचारः, साधनं धर्मविचारः। ब्रह्मबोधं प्रति धर्मस्य साधनत्वे तमेदं वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन तपसा अनाशकेन इति श्रुतिरेव भगवती प्रमाणम्। ब्रह्मबोधस्य ब्रह्मविचारे धर्मविचारस्य समर्पकत्वं यद्वा ब्रह्मविचारे साध्यत्वं कथं साधनत्वं कथं तत्र श्रुति प्रमाणम्। तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन तपसा नाशकेन इति श्रुतिरेव भगवती अत्र प्रमाणम्। यः शिवार्गमणिदीपिकायां प्राप्तम् शिवार्गमणि ये अधस्तात् यत् स्थूलाक्षरे तो श्रीकण्ठभाष्यं वर्तते जी, और सूक्ष्माक्षरे टिप्पण्यां रेखायाः अधस्तात् भवति शिवार्गमणिदीपिका। आदौ एका पंक्तिः श्रीकण्ठभाष्यस्य अस्य पृष्ठसंख्या जा रहे हैं ये लोग। ये पता नहीं है वो इंटरनेट ही यहाँ कुछ
तो हुबळी खाता है त्याला तो हुबळी लो यो आपल्याला गाडी हाँ जी हाँ जी। मैं ले आ तो बोले पता नहीं चली। क्लिक करो उसमें दोबारा कनेक्टेड हो गया। ब्रह्मबोधं प्रति धर्मस्य साधनत्वे यः तात्पर्य निर्णयः श्रुति षड्लिंग निर्णयः इति अनयोर अस्माकं वेदान्तानां ब्रह्मणि प्रामाण्येव स्थापने श्रुतिलिङ्गानाम् एव तावत् षड्लिङ्गानाम् एव तावत् उपादेयता वर्तते न तु तात्पर्यलिङ्गानां तात्पर्यलिङ्गानां केवलं प्रामाण्य प्रतिष्ठापन प्रधानम् इदं धर्मशास्त्रम् इति ज्ञापनाय उक्त उपक्रमादिकम् एव समन्वय सूत्रे संकीर्तितम्। यद्यपि उपक्रमादिस्वरूपं वेदो उपक्रमादिकरणादि ध्वनि आयाति आयाति स्वामी। साधनं विना साध्यस्य साध्य अनिष्पत्तेः साध्यं विना साध्य अनिष्पत्ति न तथा साधनं विना इति प्रमाणत्व अभिमतस्यापि प्रमेय सिद्धौ साधनत्वं साधनत्वग्राहक प्रमाणाधीनम्। प्रमाणम् अभिमतस्य प्रमेयस्य सिद्धौ साधनत्वं साधनत्वग्राहक प्रमाणाधीनम्। येन प्रमाणेन साधनत्वं गृह्यते तस्य प्रमाणाधीनं साधनत्वम्। ब्रह्मबोधं प्रधर्मसाधनत्वम् अत्र मीमांस्यते। तद् यज्ञादि अनुष्ठानेऽपि अविशिष्टम् इति ब्रह्मबोधे तस्यापि साधनत्वात् तद्विना ब्रह्मबोधस्य निष्पत्तिर्न संभवति इत्यर्थः। तो यथा साधनत्वग्राहक प्रमाणाधीनं तद्वत् यज्ञादि अनुष्ठानेऽपि अविशिष्टम् इति ब्रह्मबोधे यज्ञादि अनुष्ठानेऽपि साधनत्व ग्राहक प्रमाणाधीनत्वं साधनत्वम् इति अविशिष्टं सामान्यं तस्यापि साधनत्वात् ब्रह्मबोधस्य निष्पत्तिर्न संभवति इत्यर्थः। स्पष्टं? तस्यापि ब्रह्मबोधे तस्यापि साधनत्वात् तद्विना ब्रह्मबोधस्य निष्पत्तिर्न संभवति इति किं तद् धर्मस्य ब्रह्मबोधे साधनत्वग्राहकं प्रमाणम् इत्याकांक्षायामाह। धर्मस्य इति धर्मस्य साधनत्वं धर्मविचारस्य न धर्मस्य साधनत्वम् अत्र प्रतिपादितम् अस्ति।
तर्हि श्रुतिप्रामाण्यात् तपश्चर्या एव यज्ञादनुष्ठानेनैव परमेश्वरसन्निधानपूर्वकं तत्त्वदर्शनं तथैव मोक्षश्च भविष्यति इति मा भूद्वेदान्तविचार इत्याशङ्क्य निराकरोति न चेति। जी तदधर्मस्य धर्मस्य ब्रह्मावबोधने साधनत्वग्राहकं प्रमाणं धर्मस्य साधनत्व ग्राहकत्वं ब्रह्मबोधे। तर्हि श्रुतिप्रामाण्यात् तपश्चर्या एव यज्ञादि अनुष्ठानेनैव परमेश्वरसन्निधानं तपश्चर्यया एव तत्र यज्ञादि अनुष्ठानं तपश्चर्या इति उभयोः युगपद्यैव ग्रहणं कृतं श्रीकण्ठाचार्येण। तपश्चर्या भवति तपसा चीयते ब्रह्म, तपसा चीयते ब्रह्म इति श्रुतिः वर्तते। यज्ञादिभिः यज्ञेन दानेन तपसा नाशकेन यज्ञादि अनुष्ठानेनैव परमेश्वरसन्निधानपूर्वकं तेन यज्ञादिभिः यज्ञादीनाम् अनुष्ठानेन परमेश्वरः सन्निहितः भवति। यथा पातञ्जले स्वाध्यायादिष्टदेवता संप्रयोगः तद्वत् इहापि यज्ञादिभिः परमेश्वरः सन्निहितः भवति और तस्य परमेश्वरस्य सन्निधानेन तत्त्वदर्शनं भवति, तत्त्वदर्शनेन मोक्षः भविष्यति। तो माभूत वेदांत विचारः अत्र अथातो ब्रह्मजिज्ञासा इति माभूत इत्याशङ्क्य निराकरोति न च इति। न च कर्मणो ब्रह्मबोध साधनत्वे तदेव विचार्यमनुष्ठेयं च किमनेन वेदान्तवाक्यविचार प्रयासेन इति वाच्यम्। अस्य इति एतावता पूर्वपक्षः उपस्थापितः कि कर्मण एव ब्रह्मबोध साधनत्वे तदेव विचार्यम् अनुष्ठेयम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितं तत्र प्रोक्तम् गीतासु। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितं। तो तस्य ब्रह्मणः कर्मसु यज्ञेषु प्रतिष्ठितत्वात् कर्मज्ञानेनैव ब्रह्मज्ञानं भवति। तो पृथक् ब्रह्मज्ञानस्य का आवश्यकता ब्रह्मविचारस्य इति चेत् न इति न वाच्यं। तस्य कर्मणः फलाभिसन्धिरहितस्य पापापनयनरूप चित्तशुद्धिसम्पादनद्वारा बोधयितुत्वात् साक्षात् कर्मभिः एकः ये शिष्टपरम्परातः प्राप्ते ग्रन्थेषु न क्वापि लिखितं। तत्र उपनिषद्वाक्यं वर्तते कृष्णमहाभागः प्रणमामि नारायण। उपनिषत्सु न कर्मणा कर्म न कर किं नास्त्यकृतः कृतेन। तत्र अकृतः मोक्षः कृतेन कर्मणा न भवति। अत्र वादी कर्मज्ञानसमुच्चयवादिनां मते कर्म एव ईश्वरसन्निधानद्वारा कर्मणा परमेश्वरः सन्निहितः भवति। तेन तत्त्वज्ञानं भवति, तत्त्वज्ञानेन मोक्षः भवति। भक्त्या माम् अभिजानाति यावान्यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरम्। परमेश्वरे प्रवेश एव मोक्षः खलु। अत्र अस्य समाधानं क्रियते न च ब्रह्मणो ब्रह्मबोध साधनत्वे तदेव विचार्यम् अनुष्ठेयम्। तस्य फलाभिसन्धिरहितस्य पापापनयन रूप चित्तशुद्धि संपादन द्वारा बोधहेतुत्वात् साक्षात् कर्म नास्ति अकृतः कृतेन। अकृतः मोक्षः कृतेन कर्मणा न भवति। अकृतः मोक्षः कृतेन कर्मणा न भवति। तो कथं भवति? कर्मणां किं प्रयोजनं? फलाभिसन्धिरहित कर्मणा पाप्मा अपनयन् पाप्मा नश्यति। यः अपि संकल्पादो उच्यते ममोपात दुरितक्षय पूर्वक परमेश्वर प्रीत्यर्थम अमुक कर्म संध्या उपासना इत्यादिकं करिष्ये। तो सर्वेषां कर्मणां फलं पापापनयनम्। ज्ञानमुपपद्यते पुंसां क्षयात् पापस्य कर्मणः। तत्र मलादिभिः पाप्मना ज्ञानं न उपपद्यते। ग्रन्थान् अधीत्य ग्रन्थान् सम्यक् अधीत्य
ग्रन्थस्य तात्पर्यं निश्चित्य एव तावत् ज्ञानं न भवति। ज्ञानं भवति पाप्मना ज्ञानमुत्पद्यते पुंसां क्षयात् पापस्य कर्मणः। तो पाप्मना धर्मेण पापम् अपनुदते स्मृतिषु वर्तते न वा? वर्तते। धर्मेण पापम् अपनुदते पापापनयन रूप चित्तशुद्धि संपादन द्वारा बोध हेतुत्वं साक्षात् कर्मणां नास्ति। तथा चाभियुक्त स्मृतिः यस्येते चत्वारिंशत् संस्कारा इत्यादिना सब्राह्मणस्सायुज्यं सालोक्यं जगच्छति इत्यन्तेन गर्भाधानादि सकल कर्मणां पापमलापकर्ष संस्कार हेतुतां प्रकाशयति। यस्य एते चत्वारिंशत् संस्काराः। मतान्तरे अस्माभिः बहुधा तन्त्रसारः अत्र अधीतम् अस्माकं कक्षायां। तन्त्रसारे 48 संस्काराणां उल्लेखः वर्तते। अत्र यस्य एते 48 संस्काराः तेभ्यः किं भवति? अत्र मन्ये 48 संस्काराः 8 संस्काराः पश्चात् भविष्यन्ति। स ब्रह्मसायुज्यं सालोक्यं च गच्छति इत्यन्तेन गर्भाधानादि सकल कर्मणां पापमल अपकर्षण पापमलापकर्ष संस्कार हेतुतां प्रकाशयति। संस्काराणां हेतुत्वं किं? मलादोषापनयनं गुणाधानम्। अत्र केवलं पापापकर्षणम् एव तावत् अत्र संस्काराणां हेतुत्वं प्रकाशयति। अर्थात् संस्कृतस्य असंस्कृतस्य कर्मस्वधिकारः नास्ति। कर्मस्वधिकारे असति अन्तःकरणशुद्धिर्न भविष्यति। अन्तःकरणशुद्ध्याभावे ज्ञानं नैवोत्पत्स्यति। अतः एव ये सम्पूर्णं प्रकरणं तत्र 8 वर्षं ब्राह्मणम् उपनयीत इत्यादि आरभ्य वर्तते। तस्य विचार्यम् अनुष्ठेयम्। तर्हि श्रुतिप्रामाण्यं मा भूत् इत्याशङ्क्या तस्यादेतदेवं यद् ऐहिकामुष्मिक वरदानार्थ शिवसन्निधानपूर्वके तद्दर्शने तपश्चर्यया इव मोक्षप्रदानार्थ शिवसन्निधानपूर्वके तद्दर्शने यज्ञादि अनुष्ठानस्य कारणत्वं उदाहृत श्रुत्योच्येत न तु एव स्यादेतदेवं यत् ऐहिक आमुष्मिक वरदानार्थं। तत्र एका श्रुतिः वर्तते ऋग्वेदाने। ये श्रुति कद्रुद्राय प्रचेतसे मेढुष्टमाय तव्यसे। तद्रुद्राय प्रचेतसे मेढुष्टमाय तव्यसे वोचेमं शन्तमं हृदा वोचेम शन्तमगुं हृदये शन्तमं हृदये। अस्य सपादलक्ष आहुतिः गुग्गुलस्य संस्कृताग्नौ यदि सपादलक्ष आहुतयः दीयन्ते अनेन मन्त्रेण भगवतः परमशिवस्य साक्षात् दर्शनं भगवान् आविर्भवति। भगवान् शिवः शिवस्य प्रत्यक्षं साक्षात्कारः भवति। अत्र कथयति शिवार्कमणिदीपिकाकारः आगमेषु लिखितं क्वचित् आगमान्तरे स्यादेतदेवम् यद् ऐहिक आमुष्मिक वरदानार्थं शिवसन्निधानपूर्वके यत्र शिवसन्निधानं भवति शिवः तत्र तपः किं भवति? स्वाध्यायादिष्टदेवता संप्रयोगः। प्रणवादि मंत्राणां जपेन शिवसन्निधानं भवति। सर्वव्यापकः शिवः तदधीतम् अस्माभिः शिवदृष्टि इत्यादौ। तो तत्र सर्वव्यापकत्व भ्रमा अपनोदनम् एव तावत् तस्य सन्निधानं। स तु नित्यसन्निहितः। तद्दर्शने तपश्चर्याया इव तपसा चीयते ब्रह्म। पुरा प्रोक्तं तपसा चीयते ब्रह्म इत्यनेन स एव मोक्षदानार्थ पूर्वके तद्दर्शने यज्ञादि अनुष्ठानस्य शिवदर्शनाय यद् यज्ञं भवति तस्मिन् कद्रुद्राय प्रचेतसे इति मंत्रेण
सपादलक्षाहुति गुग्गुलस्य आहुतिभिः शिवः शिवस्य साक्षात्कारः भवति। तद्दर्शने कारणत्वम् उदाहरत श्रुत्या उच्येत। तो तद्दर्शनेन यज्ञादि अनुष्ठानं भवति, यज्ञादि अनुष्ठानेन शिवस्य दर्शनं भवति, सन्निधानं भवति। शिवस्य सन्निधानेन शिवस्तु पशुपाशमोचकः। शिवः पशूनां पाशात् पशुपाशात् जीवं मोचयित्वा मोक्षं ददाति। ईश्वरानुग्रहेण एव ईश्वरस्य पंचकृत्य परायणस्य परमेश्वरस्य अनुग्रह कृत्यं पंचमं कृत्यम् अनुग्रह मोक्ष एव तावत् जनान् मोक्षादिदानेन अनुगृह्णाति। किन्तु ये श्रुत्या एवं उच्यते इति न तु एवं, किन्तु एवं नास्ति। तपसा चीयते ब्रह्म इत्यस्य भिन्नम् अस्य अर्थः एवं न भवति। साधारणतया यत् प्रतीयते परंपरया भवति। कर्मणाम् अनुष्ठानं परंपरया ब्रह्मज्ञाने ब्रह्मबोधे साधनं भवति। किन्तु पापापनयन रूप चित्त शुद्धि द्वारा वेदांत विचारादि प्रामाण्य संपादनेन तद वेदन हेतुत्वम् एव तया उच्यते इत्याशयः। वेदांत विचारादि प्रामाण्य संपादनेन तद वेदन हेतुत्वम् येषां कस्य धर्मस्य साक्षात् नहीं, साक्षात् धर्मस्य तन्न भवति। उदाहृत श्रुतौ अप्रतीत द्वारा विशेषावगति कुत। अप्रतीत द्वारा विशेषावगति भवति प्रसक्तार्थम उत्सृज्य अप्रसक्तार्थ कल्पनम। प्रसक्तार्थम विसृज्य अप्रसक्तार्थ कल्पनम कुतस्मात् आगतम इत्याकांक्षायाम् आह तथाभियुक्त स्मृतिः। श्रुतिः स्मृतिभ्यः श्रुतिवाक्यं श्रुतीनां वाक्यानां तात्पर्यम् अर्थस्य तात्पर्यस्य उपोद्बलकत्वेन स्मृतिवाक्यानि उदाह्रियन्ते। स्मृतिवाक्यानि तत्र अभियुक्तस्मृतिः, तत्र अभियुक्त इत्यनेन गौतमस्मृतिः, गौतमस्मृतिरेव तत्र भवति। गौतमस्य एषः पुंसां परो धर्मः यद्योगेन आत्मदर्शनं गौतमीय स्मृतिः वर्तते। तो अत्र धर्म पूर्वं यद् यज्ञादिरेव धर्मः तत्सर्वं तस्य बाधा भवति। स्मार्थपक्षे साक्षात् ये युञ्जानाः युयुक्षवः युञ्जानाः युक्ताः योगारूढ़ाः इत्यादि पदव्यां प्रविष्टाः ये सन्ति जीवाः, तेषां धर्मः परः धर्मः योगेन आत्मदर्शनं। तत्र यज्ञादिरेव धर्मः दर्शपूर्णमासाभ्यां यजेत अहरः सन्ध्यां सर्वेषां मीमांसा पठितानाम् इति कृत्यानां तत्र निरासः भवति। यस्येते इत्यादि स्मृति यस्येते चत्वारिंशत् संस्कारा इत्यादिना स ब्रह्मणः सायुज्यं सालोक्यं च गच्छति। तत्र चकारेण प्रपाधानादि सकलकर्मणां यत् वेदान्तपक्षापि मनसि स्थापनीयम्। अद्वैतवेदान्तपक्षः यतो हि प्रोक्तं प्रतिज्ञातं यत् शिवार्कमणि ये श्रीकण्ठभाष्यं परमेश्वरस्य अशेष वेदान्तानां परमतात्पर्यं वर्तते इति पुरस्कृत्य श्रीकण्ठभाष्यं प्रणीतम्। अद्वैती पक्षे तु आत्मा संस्कार्यः न भवति। भवति वा? अद्वैत पक्षे आत्मा संस्कार्यः न भवति। जीवस्य संस्कारः भवति, शरीरस्य वा भवति।
आत्मा आत्मा तो संस्कार न तो उत्पाद्यः न तो आप्यः न तो पाक्यः न तो संस्कार्यः। हम्म, संस्कार्यः भवति उलूखलः, हम्म, आप्यः भवति हम्म, पयः दुग्धं, हम्म, पाक्यं भवति संयवनं, हम्म, आप्यः पाक्यः विकार्यः भवति दधिः। हम्म, आत्मनस्तु हम्म, न भवति हम्म, संस्कार्यत्वम्। हम्म, पापमलापकर्ष संस्कार हेतुतां प्रकाशयति यत्र गर्भाधानादिभिरपि आत्मनः संस्कार्यत्वं न भवति। हम्म, पापमना हम्म, आत्मनः संस्कारो हि नाम पापापकर्षणं मलापकर्षणं, हम्म, तेन आत्मनः संस्कार्यत्वं न सिद्ध्यति। हम्म, अथ व्रीहि प्रोक्षणवत् सर्वकर्मणां संस्कारगत्वे सर्व एते पुण्यलोका भवन्ति इति श्रुत्युक्त आश्रमफलस्वातन्त्र्यं न स्यादिति चेत् हम्म, हम्म, तत्र आश्रमफलस्वातन्त्र्यं अग्रे अध्येष्यामः। तो गर्भाधान पुंसवन चत्वारिंशत् संस्काराः गौतमस्मृति तत्प्रति एकैकस्यां हम्म, संस्काराणां संख्या भिद्यते, भिन्नं भिन्नं वर्तते। वर्तते। गर्भाधान पुंसवन सीमंतोन्नयन जातकर्म नामकरण अन्नप्राशन चौलोपनयनादि चत्वारि वेदव्रतानि समावर्तनं विवाह पंचयज्ञ यज्ञाख्याः देवपितृमनुष्यभूतब्रह्मयज्ञाः अपि संस्काराः। अष्टक पार्वण श्राद्ध श्रावणी आग्रहायणी चैत्र्या चैत्र्याश्वयुजी इति सप्तपाकयज्ञाः अग्न्याद्ययम् अग्निहोत्रं दर्शपूर्णमासाव अग्रयणं चातुर्मास्यानि निरूढपशुबन्धः सौत्रामणि इति सप्तहविर्यज्ञाः अग्निष्टोमोऽत्यग्निष्टो अति अग्निष्टोमः उक्तः षोडशी वाजपेयो अतिरात्रो आप्तोर्याम इति सप्तसोम संस्थाः। ये कति जाता वेदव्रतानि चत्वारि वेदव्रतानि तदनन्तरं समावर्तन विवाह पंचमहायज्ञाः देवपितृमनुष्य ब्रह्मयज्ञाः सप्तपाकयज्ञाः निरूढ़ सौत्रामि सप्तहविर्यज्ञाः और उक्त षोडशी इति सप्तसोम संस्थाः इत्येवं चत्वारिंशतं कर्माणि अनुक्रम्य तेषु संस्कार शब्दः प्रयुक्तः। न तो षोडश संस्कार गर्भाधानः अपि अत्र विचार्यताम्। गर्भाधान संस्कारः कस्य भवति? गर्भाधानः भवति विवाहात् ऊर्ध्वं प्रथमरजो दर्शनानन्तरं वधोः तत्र गर्भाधानं भवति। तो गर्भाधान संस्कारः कस्य भवति? जीवस्य गर्भाधान संस्कारः भवति। किं गर्भाधान संस्कारः वरस्य भवति वधोर्वा भवति? जायमानस्य जीवस्य गर्भाधान संस्कारः भवति। तदेव जीवः गर्भात् कस्मिन् सप्तमे मासे यदानीम् आदौ सः कलिलः डिम्बः भ्रूणः इत्यादि संज्ञां प्राप्नोति तदनन्तरं तस्य गर्भेन संयोगः भवति सप्तमे मासे। तदनन्तरं तस्य पुंसवनं भवति। तो गर्भाधान संस्कारः कस्य भवति इति विचारणीयम्। मातुः भवति पितुर्वा भवति। गर्भाधान संस्कारः भवति जीवस्य एव जायमानस्य। कथं विचारेण किं सिद्ध्यति? गर्भाधान पुंसवादि वरवध्वोस्तु केवलं पाणिग्रहणमात्रं भवति। विवाहात् ऊर्ध्वं प्रथमरजो दर्शनानन्तरं भवति गर्भाधान संस्कारः।
तो गर्भाधानेन संस्कृतः का पिता तो पितुः न भवति गर्भाधानं, मातुरपि न भवति। जायमानस्य जातकस्य गर्भाधानं भवति। कथं दिवाकर महाभाग? दिवाकर जी, जी स्वामी कर्ण गर्भाधान जी संस्कारः जीवस्य जायमानस्य भवति यद्वा मातुः पितुर्वा भवति। नहीं जायमानस्य हा? जायमानस्य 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 कस्य? जायमानस्य गर्भस्य, गर्भः अपि तस्य संज्ञा भवति। जातकस्य जायमानस्य जातकस्य गर्भाधान संस्कारः भवति। निषेकादिश्मशानान्तैः संस्कारैः संस्कृतो द्विजः। तत्र जायमानस्य एव संस्कारः, तत्र 40 कर्माणि अनुक्रम्य तेषु संस्कारशब्दः प्रयुक्तः। तो तंत्रसारे मन्ये ऋग्वेदीयानां ऋग्वेदस्य कश्चित् किं श्रौतस्मार्तसूत्रं वा प्रमाणीकृतं तन्त्रसारग्रन्थे। तन्त्रसारे 48 संस्काराणां वर्णनं वर्तते। तेन एतेषां कर्मणां व्रीहि प्रोक्षणादि कार्यान्तर उपयुक्त किंचित द्रव्यगतातिशय आधानार्थता अवसीयते। तत् किमतिशय द्रव्य साध्यं कार्यं किंच तदतिशय द्रव्यं कश्च तत्रातिशय इत्याशंकाय स ब्रह्मणः सायुज्यं सलोकतां गच्छति इति उपसंहारवाक्येन मोक्षः कार्यत्वेन अवसीयते। अत्र मोक्षः यत् मोक्षाभास एव तावत् सालोक्यं सामीप्यं सायुज्यं सार्ष्टि सायुज्यं सालोक्यं सामीप्यं सार्ष्टि सायुज्यं कैवल्यं कतिविधा भवन्ति मोक्षाः? चतुर्विधा। सालोक्यं सायुज्यं सारूप्यं सायुज्यं कैवल्यं षड्विधा। तत्र कैवल्यपर्यन्तं चतुर्विधा स्वामीजी? हाँ जी, चतुर्विधा अथवा षड्विधा? षड्विधा। तो एतेषां सालोक्यादीनाम् अस्माकं मते मोक्षाभास एव नाम भवति। ते मोक्षाभासाः इति नाम्ना उल्लिख्यन्ते। मोक्षस्तु नित्यमुक्तिपक्षे लोकेतरगमनं लोकान्तरगमनं मोक्षः न भवति। तद् सर्वेषां भूलोकम् आरभ्य और ब्रह्मलोक तदपि ऊर्ध्वलोकानां आत्मनि ब्रह्मणि अधिष्ठाने आरोपितत्वात् तत्र के प्रपञ्चैकदेशात् प्रपञ्च अन्यदेशे प्रवेशमात्रं भवति। अतैव आचार्याः येषां मोक्षाभास एव नाम कुर्वन्ति, मोक्षाभासाः भवन्ति। किन्तु अत्र अनेन स्वीकृतं सालोक्यं च गच्छति इति वेदवचनेन गर्भाधानादि सकलकर्मणां पापमलापकर्षसंस्कारयुक्तां प्रकाशयति। तो संस्कारेण अपि ब्रह्मसायुज्यं भवति, ब्रह्मसालोक्यं भवति। किन्तु तत्तु केवलं मोक्षः इत्युपसंहारवाक्येन मोक्षः कार्यत्वेन आवसीयते। तो मोक्षः कार्यं भविष्यति। यदि मोक्षः कार्यं तर्हि अनित्यं भविष्यति। मोक्षे अनित्यत्वं तद्यथैह कर्मचितो लोक क्षीयते तद्वद् अमुत्रापि तथैव अमुत्रापि कर्मचितानां लोकानां संस्काराणां स्वयं संस्कारैक प्रयोजनाय संस्काराः न भवन्ति। कर्मसु अधिकारितव्य अधिकार संपादनार्थम् एव संस्काराः भवन्ति। तो तेन संस्कारेण यदि मोक्षस्य कार्यत्वेन अवसीयते उपसंहारवाक्येन,
तथैव शिव साक्षात्कारैक साध्ये मोक्षे द्रव्यस्य साक्षात् जनकत्वाभावेन साक्षात्कार जनकं चित्तमेव साक्षात्कार द्वारा तदुपयोगी द्रव्यं तदैक द्रव्य प्रतिबंध निवृत्तेर अपेक्षितत्वात् तद्गत पापापनयनम् एव परिगणित कर्मजन्यो मलापकर्ष रूपो अतिशय इत्यवसीयते। ये स्पष्टं जातं? नहीं। मोक्षः कार्यत्वेन अवसीयते। मोक्षः कथं? तथैव शिव साक्षात्कारैक साध्ये मोक्षे। मोक्षः शिव साक्षात्कारेण एव सिद्ध्यति इति एतेषां प्रतिज्ञा वर्तते। द्रव्यस्य साक्षात् जनकत्वाभावेन साक्षात्कार जनकं चित्तमेव साक्षात्कार द्वारा तदुपयोगी द्रव्यं तद् मोक्षे कः मुक्तः इति वेदान्ति पक्षे मोक्षः भवति चिदाभासस्य जीवाभासस्य। तत्र चित्तं तदुपयोगी द्रव्यं भवति चित्तं। तत् चित्तरूपी द्रव्यं तदैकाग्र्य प्रतिबंध चित्ते एकाग्रता अत्र यत् शिव साक्षात्कारैक साध्यत्वे मोक्षे शिवैक साक्षात्कारः नाम शिवः तत्र भवति चित्तैकाग्रता। शिवे अविच्छिन्न तैलधारावत् चित्तवृत्तीनां इदानीं प्रवाहः भवति शिवतत्त्वे अहमर्थे तदानीमेव मोक्षः भवति। यतोहि विक्षिप्त चित्तस्य स्वात्मा भेदेन शिवत्वा अभ्युपगतौ नास्ति अधिकारः इत्येव मन्ये शिवार्गमणि दीपिकाकारः चित्तमेव साक्षात्कार द्वारा तदुपयोगी द्रव्यं तदैकाग्र चित्तैकाग्रे प्रतिबंध निवृत्तेरपेक्षितत्वात्। तो चित्ते यत् भवति एकाग्रताया अभावः तद्भवति पाप्मना अपनयनमेव परिगणित कर्मजन्यो मलापकर्षाख्यो अतिशय इत्यवसीयते। तो यत् मलापकर्ष संस्कार हेतुतां प्रकाशयति तद् मलापकर्ष संस्कार हेतुतायाः प्रयोजनम् अत्र शिव साक्षात्कार उपयोगी यत् चित्तं भवति तत् चित्ते असंस्कृते चित्ते विक्षेपः भवति। मल विक्षेप आवरणादिभिः मलीमसं चित्तं संस्कारेण एकाग्रतां संपाद्य चित्तैकाग्रता एव संस्काराणां प्रयोजनम् इति श्रीकण्ठ भाष्यकार श्रीकण्ठाचार्यः। अत्र अस्माकं पक्षे तु उपासनया एकाग्रता संवाद्यते। कर्मणा कर्तव्याशय शुद्धिर्भवति, उपासनया चित्तैकाग्र्यं सम्पाद्यते, तदनन्तरं विवेक वैराग्य परिपाकानन्तरं भवति ज्ञाने योग्यता। परिगणित कर्मजन्यो मलाधर्मेण पापमुपनुदति ज्ञानप्रसादेन विशुद्धसत्त्वस्ततं पश्यते निष्कलं ध्यायमानम् इत्यादि श्रुति संवादात्। ततश्च उदाहरणश्रुतौ स्मृत्यनुसारेण द्वारविशेषावगति इत्याशयः। उदाहरणश्रुतिः इत्यादि श्रुति संवादात्। ततश्चोदाहृतश्रुतौ स्मृत्यनुसारेण विशेषावगतिः इत्याशयः। ननु यज्ञादीनां द्वारविशेषावगतिः भवति तद्वारेण साक्षात् नहीं। अच्छा। उदाहृतश्रुतिः स्मृत्यनुसारेण। यतो उदाहृता श्रुतिः किम् आसीत्? उदाहृतश्रुतिः आसीत् यज्ञेन दानेन तपसा नाशकेन उदाहृतश्रुतिः। तमेदं वेदानुवचनेन ब्राह्मणा विविदिशन्ति यज्ञेन दानेन तपसा अनाशकेन उदाहृतश्रुतिः। तत्र स्मृतिः उदाहृतश्रुतिः स्मृति अनुसारेण द्वारविशेषावगतिः उदाहृतश्रुतौ
तमेतं वेदानुवचनेन उदाहरतं श्रुतौ और स्मृति ही यस्येते चत्वारिंशत् संस्काराः स ब्रह्मणः सायुज्यम् इत्यादि स्मृति इत्यादि स्मृति अनुसारेण द्वारविशेषावगतिरित्याशयः। अत्र वादिना शंका क्रियते ननु यज्ञादीनां प्रोक्षणादिवत् गुणकर्मत्वे अर्थकर्मत्वं न स्यात् तथा च प्रयो द्रव्योपसर्जनत्वं न स्यात् तथा च द्रव्योपसर्जनत्वं विना स्वातन्त्र्येण पुण्यलोकप्राप्तिफलत्वं फलकत्वं श्रूयमाणं विरुध्येत इत्याशंक्यते। यज्ञादि प्रोक्षणादिवत् गुणकर्मत्वे यज्ञादीनां गुणकर्मत्वम् अर्थकर्मत्वं वा प्रोक्षणादिवत् अर्थकर्मत्वं यदि नास्ति गुणकर्मत्वं नास्ति तो यदि गुणकर्मत्वं तदि अर्थकर्मत्वं नास्ति तथा च द्रव्योपसर्जनत्वं न स्यात् तथा च द्रव्योपसर्जनत्वं विना स्वातन्त्र्येण पुण्यलोक प्राप्तिफलकत्वं श्रूयमाणं विरुध्येते इत्याशंक्यते। तत्र स्वातन्त्र्येण कर्मणां पुण्यलोक फलप्राप्तिर्न भविष्यति। मीमांसकानां मते तु अपूर्वादि जनकत्वेन अपूर्वाद्वारा एव तेषां फलं भवति स्वातन्त्र्येण नहीं। यापि अत्र स्वातन्त्र्येण पुण्यलोक प्राप्तिफलकत्वं श्रूयमाणं विरुध्येत इत्याशंक्याः। इतः अग्रे पठ्यताम्। अथ व्रीहि प्रोक्षणवत् सर्वकर्मणाम् अथ व्रीहि प्रोक्षणवत् सर्वकर्मणां संस्कारकत्वे मूले श्रीखण्डभाष्ये मूले अथ व्रीहि प्रोक्षण सर्वकर्मणां संस्कारकत्वे सर्व एते पुण्यश्लोका भवन्ति इति श्रुत्युक्ताश्रम फल स्वातन्त्र्यं न स्यादिति चेन्न पुण्यलोक फलाभिसन्धिपूर्वक कर्मणां स्वातन्त्र्येऽपि तदभिसन्धिरहितेन पुंसानुष्ठित कर्मणां चित्तशुद्ध्यादि संस्कार जनकत्व उपपत्तेः तथा च तस्य पुंसो यदेव ज्ञानफलं तदेव कर्मफलं च। यथा व्रीहि प्रोक्षणं उत्पत्ति पूर्व हेतुतया स्वर्गे समुच्चीयते तथा कर्मणि ज्ञान प्रयोजकतया मोक्षे समुच्चीयन्ते। अच्छा एतावता ये अथ इति पुण्यलोक प्राप्ति फलकत्वं श्रूयमाणो विरुध्येत स्वातन्त्र्येण। तो अत्र उच्यते दृष्टादृष्टो भयार्थ अंगानां सृष्टिकृतादीनां त्यागांशेन अर्थकर्मकत्वम् अग्न्यादि उद्देशेन त्यक्तस्य पुरोडाशादि द्रव्यस्य प्रक्षेपांशेन प्रतिपत्तिरूपतया गुणकर्मत्वं च दृष्टम्। यत्पुरा वादिना आशंकितं प्रोक्षणादिवत् गुणकर्मत्वे सति अर्धकर्मत्वं न भविष्यति तत् एतेषु तु भवति। दृष्टादृष्ट उभयार्थांगानां सृष्टिकृतादीनां सृष्टिकृतोमे त्यागांशेन अर्थकर्मत्वम् अग्न्यादि उद्देशेन त्यक्तस्य पुरोडाशादिद्रव्यस्य प्रक्षेपांशेन प्रतिपत्तिरूपतया गुणकर्मत्वं च दृष्टम्। सृष्टिकृतो में गुणकर्मत्वमपि भवति और अर्थकर्मत्वमपि भवति। अग्ने सृष्टकृत तो सृष्टकृत तत्र सृष्टकृतादीनां त्यागांशेन कर्मकर्तृत्वम् अग्न्यादि उद्देशेन अग्ने सृष्टिकृते अग्न्यादि उद्देशेन त्यक्तस्य पुरोडाशादिद्रव्यस्य प्रक्षेपांशेन प्रतिपत्तिरूपतया गुणकर्मत्वं च दृष्टम्। ओहे अत्र अस्य किं भवति अतिव्याप्तिः। तथा इह अस्मिन् प्रसंगे यज्ञादीनाम् अभिसन्धिविशेष प्रवृत्त प्रयोग भेदेन अर्थकर्मत्व गुणकर्मत्वयोर् नास्ति विरोधः इत्याशयेन परिहरति न इति।
अत्र ननु विद्यां च विद्यां च इति श्रुतिदर्शनात् ये न इति पुरा यत् श्रुतिवाक्यम् उदाहृतं सर्व एते पुण्यलोका भवन्ति तत्र गुणकर्मत्व अर्थकर्मत्व इत्यादि वितण्डाम् उपस्थाप्य एभ्यः श्रुतिप्रामाण्यम् आशङ्कितम् वादिनः यद्वा स्वयं स्थूणानि खनन्यायेन पूर्वपक्षं परिकल्प्य तन्निरस्तं केन अपय्यदीक्षितमहाभागेन दृष्टो भयार्थांगानां सृष्टिकृतादिषु तु उभयत्र अर्धकर्मत्वं गुणकर्मत्वं सहभुवौ तथेह यज्ञादीनाम् अभिसन्धिविशेषप्रवृत्तप्रयोगभेदेन अर्धकर्मत्व गुणकर्मत्वयोः नास्ति विरोधः इति आशयेन परिहति नेति ननु न इति न इति भवतः चेत् न पुण्यलोक फलाभिसंधि पूर्वक कर्मणां स्वातंत्र्येऽपि तदभिसन्धिरहितेन पुंसानुष्ठित कर्मणां चित्तशुद्ध्यादि संस्कार जनकत्वोपपत्तेः एतेषां पुण्यफला सर्वे एते पुण्यलोकाः भवन्ति अतु केवलं पुण्यलोक यासया ये कर्मादीनां तिष्ठन्ति तेभ्यां तेषां चित्तशुद्धिर्न भवति इति परंपरया ज्ञायते फलाभिसन्धि पूर्वकं कर्मणां स्वातन्त्र्येऽपि स्वातन्त्र्येण तत्र आश्रम फलस्वातन्त्र्यं न स्यात् इति चेत् श्रुतियुक्त आश्रम फलस्वातन्त्र्यं तत्र स्वातन्त्र्ये सति अपि फलाभिसन्धिरहितेन पुंसानुष्ठितकर्मणां चित्तशुद्ध्यादि संस्कार जनकत्वोपपत्तेः ये फलाभिसन्धिरहितं कर्म कुर्वन्ति ईश्वरार्पणबुद्ध्या यद्वा ईश्वरार्पणबुद्ध्या यद् क्रियते तत् चित्तशुद्धिः तेन चित्तशुद्धिः भवत्येव फलाभिसन्धि सहितस्य चित्तशुद्धिः तेन कर्मणा न भवति फलाभिसन्धिरहितस्यैव भविष्यति तथा संस्कारजनकत्वोपपत्तिः चित्तशुद्ध्यादि संस्कारजनकत्वम् अत्र संस्कार इति पदेन मुख्यतया संस्कारः चित्तस्यैव स्वीकृतः श्रीकण्ठाचार्येण ननु विद्यांच विद्यांच इत्यादि श्रुति दर्शनात् कर्मणामपि ज्ञानवत् साक्षात् मोक्षफलत्वेन अर्थकर्मकत्वम् एव अङ्गीकर्तुं युक्तम् इति ज्ञानकर्मसमुच्चयवादि शङ्कां समुच्चय श्रुतीनां कर्मसमुच्चय रूप विषय प्रदर्शनेन निराकरोति तथा चेति तथा च तस्य पुंसो यदेव ज्ञानफलं तदेव कर्मफलं च तथा च ननु गुणकर्मत्व स्वीकारे यज्ञादीनाम् अंगत्वं स्यात् गुणकर्मणाम् अंगत्व नियमात् गुणकर्म ये स्वातंत्र्येण न भवति आधानादीनाम् अपि अग्न्यादीन् प्रति अंगत्वेन तद अभ्यभिचारादित्याशंक्या इष्टापत्या परिहरति अत इति गुणकर्मत्वं यज्ञादीनाम् अंगत्वं भवति गुणकर्मत्व स्वीकारे यज्ञादीनाम् अंगत्वं स्यात् यथा अग्न्याधानम् अग्न्याधानादीनामपि अग्न्यादीन् प्रत्यंगत्वेन तदभ्यभिचारादि इत्याशंक्या इष्टापत्या परिहरति अत इति भवतां स्वास्थ्यं समीचीनं वर्तते अतो गुणकर्मत्वाद् अंगत्वम् एतेषां ननु नित्यविधि प्राप्तस्य ज्योतिष्टोमादेः इति कर्तव्यतात्वविरोधात् न संस्कारकता सिद्धिरिति चेत न तो गुणकर्मत्वांगत्वम् एतेषाम् इति स्थापितम् अतः अत्र विप्रतिपत्तिः क्रियते विप्रतिपत्तिर्भवति नित्यविधि प्राप्तस्य ज्योतिष्टोमादैः दर्शपूर्णमासाभ्यां ये ज्योतिष्टोमादैः इति कर्तव्यतात्वविरोधात् ज्योतिष्टोमादीनां ज्योतिष्टोमादि नित्यविधि प्राप्ताः तो इति कर्तव्यता विरोधात् न संस्कारकता सिद्धिरिति चेत न तत्र संस्कारकता सिद्धिः चित्तस्य संस्कार ज्योतिष्टोमः भवति किम्
अग्निष्टोमोत्यष्टो तत्र सप्त ज्योतिष्टोमादयः ज्योतिष्टोम वर्तते आप्तोरियम पाकयज्ञः नहीं अनेन आप्तोरियम अग्निष्टोमो अत्यग्निष्टोम उक्त षोडशी वाजोतिरसोम सोम संस्था सोम हविर संस्था भवति अत्र अग्निष्टोमादीनां ज्योतिष्टोमादीनां ज्योतिष्टोमेन यजेत स्वर्गकामः किं वाक्यं स्मर्यते ततो गुणकर्मत्वात् अंगत्वमेतेषां कर्माणि ज्ञानप्रयोजकतया मोक्षे समुच्चीयन्ते। तो कर्माणि स्वात् कर्म ज्ञानयोः समुच्चयः कथं ज्ञानप्रयोजकतया मोक्षे समुच्चीयन्ते। अतो अत्र यहापि यन्नैवं तन्नैवं शुकवामादिषु सनत्कुमारादिषु ते जात एव शुद्धचित्ताः भवन्ति। तत्र चित्तवताम् और एकाग्र वृत्ति युक्तानां कर्मणा ज्ञाने मोक्षे समुच्चयः नापि स्यात्। साधारणानां मुमुक्षूणां कृते कर्मणाम् अनुष्ठानम् अपरिहार्यम्। अतो गुणकर्मत्वात् अंगत्वमेतेषां ननु नित्य विधि प्राप्तस्य ज्योतिष्टोमादये इति कर्तव्यतात्वविरोधात् न संस्कारगता सिद्धिरिति चेत् ननु ननु को गद विद्यांच इत्यादि श्रुति दर्शनात् कर्मणामपि ज्ञानवत् साक्षात् मोक्षफलत्वेन अर्थकर्मत्वमेवाङ्गीकर्तुं युक्तं तस्य कर्मणां यथा विद्यांच स्तद्वेदो भयं सह विद्यया मृत्युं तीर्त्वा अविद्यया अमृतमश्नुते अविद्यया मृत्युं तीर्त्वा विद्यया अमृतमश्नुते इत्येव वर्तते। कर्मणामपि ज्ञानवत् साधु कर्म विद्या नाम कर्म अविद्या नाम कर्म विद्या नाम उपासना। तो कर्मवत् उपासना एव ज्ञानम्। दर्शनात् कर्मणामपि ज्ञानवत् साक्षात् मोक्षफलत्वेन कर्मत्वम् एव अङ्गीकर्तुं युक्तम् इति चेत् ज्ञानकर्मसमुच्चय वादिशङ्कां समुच्चयश्रुतीनां कर्मसमुच्चयरूप विषयप्रदर्शनेन निराकरोति। ये ननु इत्यनेन ज्ञानकर्मसमुच्चयवादिनां शङ्का प्रस्तुतम्। तस्य निराकरणं भवति तथा चेति। तथा च ननु गुणकर्मत्व तथा च को वर्तते तथा च तस्य पुंसो यदेव ज्ञानफलं तदेव कर्मफलं च। ननु गुणकर्मत्व स्वीकारे यज्ञादीनाम् अंगत्वं स्यात् गुणकर्माङ्गत्व नियमात् आधानादीनाम् इति पठितम्। अंगत्वेन आधानादीनामपि अग्न्यादीन् प्रत्यङ्गत्वेन तदव्यभिचारात् इत्याशङ्क्य इष्टापत्या परिहरति अत इति। अच्छा जातं ननु गुणकर्मत्वेन अङ्गीकृत्य पुण्यलोकसाधनत्वेन प्राधान्यं न सम्भवति। सृष्टिकृतादिषु अङ्गेषु गुणकर्मत्वात् अर्थकर्मत्वयोर् इव अङ्गत्वस्य फलसाधनत्वरूपप्रधानत्वस्य च क्वचिदप्येकस्मिन् कर्मणि समावेशा दर्शनात् स्वर्गसाधनता प्रधानस्य कुण्डपायिनाम् अयनमध्यगततया तदङ्गस्य चाग्निहोत्रस्य प्रकरणभेदेन भेदादित्याशयेन शङ्कते ननु इति। ननु नित्यविधि प्राप्तस्य ज्योतिष्टोमादे इति कर्तव्यता विरोधात्म संस्कारगता सिद्धिरिति चेत् ये मूलं स्पष्टं जातं। वस्य शङ्कायाः मूलं कुत्र वर्तते अत्र वर्तते कर्मत्वेन अङ्गत्वे पुण्यलोकसाधनत्वेन प्राधान्यं न सम्भवति। सृष्टिकृतादिषु अत्र पुनः अनेन वादिना विस्मारितम्। तत्र सर्व एते पुण्यलोका भवन्ति। गुणकर्मत्वे सति अर्थकर्मत्वे सति उभयोः पुण्यलोकत्वं यावत् सृष्टिकृतादिषु अङ्गेषु गुणकर्मत्वात् अर्थकर्मत्वयोर् इव अङ्गत्वस्य
अत्र सृष्टकृत ये पुरा सृष्टकृत पुरा उदाहृतं मुनिना सृष्टकृते गुणकर्मत्वम् अर्थकर्मत्वम् उभयोः उभयोः किं किं वर्तते गुणकर्मत्व विरोधः नास्ति विरोधः नास्ति अग्ने सृष्टकृते स्वायति वयम् एकस्मिन् अंशे किं भवति न विरुध्येत श्रूयमाणं विना को वर्तते अर्थकर्मत्वं सृष्टकृत अग्नेः सृष्टकृतेन सृष्टकृतादीनां त्यागांशेन अर्थकर्मत्वम् अग्न्यात् उद्देशेन गुणकर्मत्वम् तत्र सृष्टक्रमे सृष्टिकृतादिषु अंगेषु गुणकर्मत्वा अर्थकर्मत्वयोरिव अंगत्वस्य फलसाधनत्वरूप प्रधानत्वस्य च क्वचिदपि एकस्मिन् कर्मणि समावेशात् दर्शनात्। तो ये सृष्टिकृतादौ सृष्टिकृत व्यतिरिक्ते कस्मिंश्चिदपि कर्मणि उभयोः एकस्मिन् कर्मणि समावेशः न भवति। वादिना अत्र शंका क्रियते स्वर्गसाधनतया प्रधानस्य कुण्डपायिनाम् अयनमध्यगततया तदंगस्य चाग्निहोत्रस्य प्रकरणभेदेन भेदात् इत्याशयेन शंकते। फलसाधनत्वस्य अंगत्वेन तावद् वस्तुविरोधः फलसाधनत्वस्य फलांगत्वरूपत्वात् अन्यांगस्य वा अन्यशब्दोक्तफलसाधनरूपत्वात् एकस्य कर्मणः प्रयोगभेदेन अनेकफलसाधनत्वस्य योगसिद्ध्यादिकरणादिसिद्धत्वात् योगसिद्ध्यधिकरण सिद्धत्व योगसिद्ध्यधिकरण वार्तायां वर्तते यद्वा ब्रह्मसूत्रे वा नापि शब्दविरोधः विनियोजकविधिभेदसत्वात् अथापि अन्यत्र अदर्शनेन यदि विरोधः आपाद्यते तत्र कारणतया इति ज्योतिष्ठोमारे इति कर्तव्यता तो विरोधात् न संस्कारकता सिद्धिरिति चेत् न कारणतया अग्रे पठ्यताम् स्वातन्त्र्यविध्यन्तरविहितस्य अत्र मूल कारणतया अतो कारणतया स्वतंत्र विध्यंतर विहितस्य सौत्रामणि बृहस्पति सवादेः अग्निचयन वाजपेयाद्यंगत्ववत् उभय विधि बलात् उभय सिद्धेः अतो तो संस्कारगता सिद्धिर न भवति इति वादिना यथाशंकितं तस्य उत्तरं दीयते कारणतया तस्य समाधानं क्रियते कारणतया स्वतंत्र विध्यंतर विहितस्य तत्र स्वतंत्र विधिर्या भवति श्रुति उक्त आश्रम फल स्वातंत्र्य ये स्वातंत्र्य विधि तस्य अंतर्विहितं यत् सौत्रामणि बृहस्पति सत्सवादेर अग्निचयन वाजपेयादि अंगत्ववत् उभय विधि बलात् उभय सिद्धेः उभयोः गुणकर्म अंगत्व गुणकर्मत्वम् और अंगकर्मत्वम् उभयोः युगपत् सिद्धिर्भवति। कथम उभय सिद्धि कथम भवति यथा सौत्रामणि बृहस्पति सवादैः अग्निचयन वाजपेयादि अंगत्ववत् सौत्रामणि यज्ञे बृहस्पति सवादैः तत्र अग्रे सटीकायां भवति कारणतया यथा यजेत सौत्रामण्या अपत्नीकोऽप्यसोमपः सौत्रामण्या अपत्नीकोऽपि असोमपः यजेत माता पितृभ्यां मृणार्थाद् यजेत इति वचनम् ब्रह्मवर्चसकामो बृहस्पतिसवेन यजेत इत्यादिभिः श्रुतिभिः स्वातन्त्र्येण फलकारणतया विहितस्यापि सौत्रामणि बृहस्पतिसवादैः अग्निं चित्वा सौत्रामण्या यजेत वाजपेयेन इष्ट्वा बृहस्पतिसवेन यजेत तेन इष्ट्वा
राजा राजसूयेन यजेत इत्यादि वचनैर अग्निचयन वाजपेयाङ्गत्वेनापि विधानं दृश्यते। तो ये वाजपेयादि सौत्रामणि बृहस्पति सव अग्निचयन वाजपेयादि अंगत्ववत्। तो वाजपेयादि अंगत्ववत् किम यजेत सौत्रामण्य अपदनिको प्रसोमपः माता ऋणार्थात् यजेत इति वचनात् ब्रह्मवर्चस कामो बृहस्पति सेवेन यजेत इत्यादि श्रुतिभिः स्वातंत्र्येण फल कारणतया विहितस्यापि सौत्रामणि बृहस्पति समाधेः सवाधेः अग्निं चित्ता सौत्रामण्या यजेत वाजपेयेन इष्ट्वा बृहस्पति सेवेन यजेत तेन इष्ट्वा राजा राजसूयेन यजेत इत्यादि वचनैः तेन इष्ट्वा राजा राजसूयेन यजेत तत्र वाजपेयेन इष्ट्वा बृहस्पति सेवेन यजेत वाजपेयेन ये बृहस्पति सवे येषां राज्ञाम् अधिकारः भवति किं बृहस्पति सवे राज्ञाम् अधिकारः न भवति बृहस्पति सवे तेन इष्ट्वा वाजपेयेन इष्ट्वा वाजपेयमपि राजा राजसूयेन यजेत इत्यादि वचनैः अग्निचयन वाजपेयाङ्गत्वेन विधानं दृश्यते। वाजपेयनङ्ग तत्र बृहस्पति सवेन ब्रह्मवर्चस कामो बृहस्पति सेवेन यजेत राज्ञां ब्रह्मवर्चस्विता कामः न भवति राजानः अतः तेन इष्ट्वा इति तेन इति वाजपेयेन इष्ट्वा राजसूयेन इत्यादि वचनैः अग्निचयन वाजपेयाङ्गत्वेनापि विधानं दृश्यते इत्यर्थः। ननु फलार्थात् सौत्रामणि बृहस्पति सवादैरङ्गभूतं तत् सौत्रामणि बृहस्पति सवाधिकं कौण्डपायिनाम् अयनाग्निहोत्रम् इति न्यायेन कौण्डपायिना कश्चित् कौण्डपायिनाः के शाखीयाः भविष्यन्ति तेषाम् अयनाग्निहोत्रम् एकस्मिन् अयने एकवारम् अग्निहोत्रं क्रियते अयनाग्निहोत्रम् इति न्यायेन प्रकरणभेदात् भिन्नम् इति चेत् तदुच्यते उभयसिद्धे अत्र उभयसिद्धिः अर्थगुणत्वम् और गुणकर्मत्वम् अर्थकर्मत्वं गुणकर्मत्वम् अयोः सिद्धिः एकस्मिन्नेव यज्ञे भवति। अच्छा इति न्यायेन प्रकरणभेदात् भिन्नम् इति चेत् अत्र शङ्का भवति फलार्थात् सौत्रामणि बृहस्पति सवादैर अङ्गभूतं सौत्रामणि बृहस्पति सवादै सौत्रामणि बृहस्पति सवादैः सौत्रामणि बृहस्पति अंगभूतं तत् सौत्रामणि बृहस्पति सवाधिकं कौण्डपायिनां किं भवति अग्निहोत्रं कौण्डपायिनाम् अयनाग्निहोत्रम् इति न्यायः सौत्रामणि बृहस्पति सवाधिकं कौण्डपायिनाम् अयनाग्निहोत्रम् इति न्यायेन प्रकरणभेदात् भिन्नम् इति चेत् तत्र यत् अग्निचयन वाजपेयाङ्गत्वेन विधानं दृश्यते इत्यादिवत् सर्वं पृथगेव भवति किन्तु वाजपेय यज्ञ कर्तृभ्यः सौत्रामणि यागमपि कृत्वा बृहस्पति समपि कृत्वा अग्निचयनमपि कृत्वा वाजपेय यज्ञस्य अधिकारः सिद्ध्यति किन्तु पृथक् पृथक् एव वर्तते तत् पृथक् प्रकरणभेदात् भिन्नं प्रकरणभेदात् भिन्नं वर्तते किन्तु कौण्डपायिनाम् अग्निहोत्रम् इति न्यायः वर्तते कौण्डपायिनाम् अग्निहोत्रम् इति न्यायेन प्रकरणभेदात् भिन्नम् इति चेत् ये वादिनः आशङ्क्यते तत्र उच्यते उपसद्भिश्चरित्वा मासम् अग्निहोत्रं जुहोति उपसद् कश्चित् यज्ञाङ्गः भवति तेन मासम् अग्निहोत्रं जुहोति अग्निहोत्रं जुहोति इत्यादि इति वाक्यसन्निधिः पठिते तदना जुहोति इति वाक्य इव न जुहोति पदश्रवणमात्रेण नित्याग्निहोत्र प्रत्यभिज्ञा भवति। दधना जुहोति इति वाक्य इव इति वाक्यवत् जुहोति इव तद्दधना जुहोति यथा अस्मिन् वाक्ये भवति तथा इव जुहोति पदश्रवणमात्रेण नित्याग्निहोत्र प्रतिभिज्ञा न भवति। कथम् इति दधना जुहोति प्रकरणान्तरत्वात् इति प्रकरणभेदात् भिन्नम् इति चेत् इत्यस्य व्याख्या अग्रे अस्मिन् वाक्ये भवति। तथा
अग्निहोत्रं जुहोति इत्यादि वाक्य सन्निधि पठिते दधना जुहोति इति वाक्य इव न इत्यादि वाक्य इव न जुहोति पदश्रवण मात्रेण न जुहोति पदश्रवण मात्रेण न जुहोति पदश्रवण मात्रेण अग्निहोत्रं जुहोति दधना जुहोति तो केवलं जुहोति इति पदस्य श्रवणेनैव नित्य अग्निहोत्र प्रत्यभिज्ञा न भवति। नो अग्निहोत्रे आहार अग्निः किम् उदिते जुहोति अनुदिते जुहोति इत्यादिवत् तस्य प्रत्यभिज्ञा न भवति। कथं यतोहि तत्र पुनः प्रकरणान्तरत्वात् दधना जुहोति भिन्नं प्रकरणम् अग्निहोत्रं जुहोति भिन्नं प्रकरणं तो केवलं जुहोति इति श्रवणेनैव तत् जुहोति इति पदस्य तत्र प्रत्यभिज्ञा न भवति। नित्याग्निहोत्र प्रत्यभिज्ञा न भवति। अग्निहोत्र नाम्ना तत्प्रत्यभिज्ञानेन तत्रैव जुहोति इति पदस्य वर्तनम् इति न घटते। विहितस्य तस्य पुनर्विधान अनपेक्षणात् मासगुणविधानार्थं तदनुवाद इत्यपि न युज्यत इति युज्यते। तस्मिन् उपसदनानन्तर्यम् उपसद कश्चित् भवति उपसद्भिश्चरित्वा मासमग्निहोत्रं जुहोति इति इत्यत्र उपसद्भिः आनन्तर्यगुणस्यापि विधेयत्वेन अनेक गुणविधान रूप वाक्य भेदापत्तेः। उपसद्भिश्चरित्वा मासमग्निहोत्रं जुहोति। उपसद् विना उपसद् अत्र आनन्तर्यम् उपसद आनन्तर्यम् अनन्तरं मासमग्निहोत्रं जुहोति इति विधान रूप वाक्यात् वाक्य भेदापत्तेः। तो एवं तत्र पुनः प्रकरणभेदः तत्र बहुनां तत्र भेदा गुणविधान रूप वाक्य भेदापत्तेः। अनेक गुणविधान रूप वाक्य भेदः प्रसज्यते। तस्मात् नाम प्रत्यभिज्ञापिते कर्मण्याख्यातं वर्तत इत्येवं न नाम परतन्त्रम् आख्यातम्। तस्मात् नाम प्रत्यभिज्ञापते कर्मणि आख्यातं वर्तते इत्येवं न नाम परतन्त्रम् आख्यातम्। महाभाग नारायण। तस्मात् नाम प्रत्यभिज्ञापिते कर्मणि आख्यातं वर्तते आख्यातं वर्तत इति एवं न नाम परतन्त्रम् आख्यातम्। सत्यमिति यदा आख्यात प्राधान्यमेव आख्यातं स्यात् नाम भवेत् न वा भवेत्, परन्तु नाम भवेत् तर्हि आख्यातं भवेदेव। सर्वं वाक्यं क्रियायां परिसमाप्यते इति न्यायात्। इति नामैव आख्यात परतन्त्रं किं आख्यातेन विधीयमाने नित्या अग्निहोत्रात् भिन्ने कर्मणि नाम वर्तत इति नामैव आख्यात परतन्त्रम्। जी एकं यास्क बस्करं स्वामी पदा भाव प्रधानम् आख्यातम् इति वाक्यस्य भाव प्रधानं भवति। भाव प्रधानम् आख्यातम्। जी सर। अत्र अनेन अपय्य दीक्षित महाभागानां मते नामैव आख्यात परतन्त्रं जी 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 सर्वेषां न नाम परतन्त्रम् आख्यातम्। जी सत्यं स्वामी पदा नामैव आख्यात परतन्त्रम्। अतः तत्र नाम्ना प्रत्यभिज्ञानम् अकिञ्चित्करम् इति युज्यते कर्मभेदः। जी जी नाम्ना प्रत्यभिज्ञानम् अकिञ्चित्करम् इति किञ्चित् के.वी. कृष्ण महाभाग भवता तावत् मूलं उपपत्तेः मोक्षमुच्यन्ते अतो सौत्रामणि बृहस्पति अतो यावत् उद्यते ज्ञानं तावद् अनुष्ठेयानि कर्माणि ननु विविदिशन्तीति श्रवणात् कर्मणां ज्ञानेच्छा समुदय
समुदयपर्यन्तम् अनुष्ठानमिति चेन्न सारमेतत् इच्छाया अपुरुषार्थत्वात्। अतः कर्मणां ब्रह्मबोधसाधनानां विचारस्यानन्तरं ब्रह्मबोधकशास्त्रारम्भः समुचितः। अच्छा, अतो यावद् उद्यते ज्ञानं तावदनुष्ठेयानि कर्माणि। मुनीषा उपदेश पंचके वर्तते। वेदो नित्यमधीयतां तदुदितं कर्मस्वनुष्ठीयतां तद्वाक्यश्च विचार्यतां श्रुतिशिरो वाक्यं। वेदो नित्यमधीयतां तदुदितं कर्मस्वनुष्ठीयतां तेनेशस्य विधीयताम् अपचितिः। वाक्यैरपि तत्र ये आद्य शंकराचार्य वर्याणां यत् पञ्चश्लोक वर्तते तत्र। तदेवमेव वर्तते उपदेश पंचके। अतो यावत् उद्यते ज्ञानं तावदनुष्ठेयानि कर्माणि। अच्छा, अतः शक्यते यत्र प्रसिद्ध सौत्रामण्यादि अनुवादेन अग्निचयनादिकं प्रत्यङ्गत्वमात्र विधानं ननु अत्रापि एकस्मिन्नेव वाक्ये नाम्ना दूरस्थस्य प्रतिभिज्ञापनं तस्याङ्गत्वेन विधानं चेति व्यापारद्वयावशेषात् वाक्यभेदः स्यात् इति चेत् न। सौत्रमण्यादि अनुवादेन अग्निचयनादिकं प्रत्यङ्गत्वमात्र विधानं भवतु नाम ननु अत्रापि एकस्मिन्नेव वाक्ये नाम्ना दूरस्थस्य प्रत्यभिज्ञापनं तस्याङ्गत्वेन प्रत्यभिज्ञापनम् अत्र किं वर्तते अनभिहितान्वयः अनभिहितान्वय इति अर्थे प्रत्यभिज्ञानं प्रत्यभिज्ञापनम् इति पदं प्रयुक्तं। कथं रामसलाई महोदय? दूरस्थस्य प्रत्यभिज्ञापनं तस्याङ्गत्वेन विधानं चेति व्यापारद्वयावेशात् वाक्यभेदः स्यात् इति चेत् न। अच्छा, तो दूरस्थस्य प्रत्यभिज्ञापनं सोऽयं देवदत्त इत्यादिवत्। जी जी। और दूरस्थस्य प्रतिभिज्ञापनम् एकस्मिन्नेव वाक्ये नाम्ना दूरस्थस्य प्रतिभिज्ञापनं तस्य अंगत्वेन विधानं चेति व्यापारद्वयावेशात् वाक्यभेदः स्यात्। सत्य इदमेव प्रतिभाति। वाक्ये आख्याते सर्वं विशेषणं भवति, एकवाक्यता भवति। यदि स्वतः तस्य स्वातन्त्र्यं परिकल्पनीयं तदनुरोधेन पुनः क्रिया कल्पनीया भवति। वाक्य अयमेव वाक्यभेदः अस्माभिः उत्पाद्यते व्यापारद्वयावेशात्। हाँ, व्यापारद्वयावेशात्। यथा स्वामिपदः एकं वाक्यमस्ति, हाँ, पश्य मृगो धावति, तत् त्वं पश्य मृगो धावति इति वाक्यभेदः। और मृग कर्तिक धावन कर्मकं दर्शनं यत् मृग कर्तिकं धावन कर्मकं दर्शनम् एकस्मिन् वाक्ये तद् वाक्ये एक वाक्यता अस्ति। यतः यदि क्रियाद्वयं भवति वाक्यभेदः न भवति। हाँ, वाक्यभेदः वादिना आशङ्क्यते व्यापारद्वयावेशात् वाक्यभेदः स्यात् इति चेत् न। न सत्यं कथमिति। जी जी। प्रत्यभिज्ञापनस्य पदार्थस्मृतिवत् पदमात्रकृत्यतया तत्प्रसंग अनवतारात्। जी जी। हाँ, प्रतिभिज्ञापनं नाम जी जी पदार्थ स्मरणमात्रं तद्वत् पदमात्र कृत्यतया जी जी तत्प्रसंग अनवतारात् तस्य प्रसंगस्य अनवतारात् जी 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 वाक्यभेदः न भवति। हाँ, उपात्तस्यैव विधेयता कश्चित् नियमः अस्ति। यद् यस्य उपादानं तस्यैव विधेयता अस्ति। अन्यथा गृहमेधीय प्रकरणवर्ती न्याय गृहमेधीय प्रकरणवत् गृहमेधीय प्रकरणवर्ती
प्रवृत्तिनि आज्य भागो यजति। हाँ हाँ वही तो कर रहा करके रखे जा रहे हैं। प्रतिभिज्ञान मात्र से पदार्थ स्मृतिवत पदमात्र कृत्यतया तत्प्रसंग नवतारात अन्यथा गृहमेदीय प्रकरणवर्ती न्याय प्रकृतिनि आज्यभागो यदिति इति वाक्येषु वाक्येऽपि आज्यभागना दार्शपूर्णमासिकाौ आज्यभागौ प्रतिभिज्ञा तयोर्गृहमेदीयाङ्गत्वेन विधाने वाक्यभेदः स्यादिति तत्रापि प्रसिद्धौ आज्यभाग कर्म धर्मकर्मान्तर विधि अंगीकार प्रसंगात्। इदानीम् उदाहरणं तत्र हेतुः वर्तते तत्प्रसंग अनवतारात् अंगत्वेन विधानं चेति पदमात्र कृत्यतया तत्प्रसंगानवतारात् इति हेतुः। अत्र उदाहरणं नो चेत् गृहमेधीय प्रकरणवर्तीनि आज्यभागो यजति इति अस्मिन् वाक्ये आज्यभाग नाम्ना दार्शपूर्णिकाओ आज्यभागो प्रत्यभिज्ञाप्य गृहमेधीय प्रकरणे यथा दर्शपूर्णिमास आज्यभागं तत्र प्रतिभिज्ञाप्य तयोर्गृहमेधीयाङ्गत्वेन विधाने वाक्यभेदः स्यात्। तत्रापि प्रसिद्ध आज्यभाग धर्मकर्मान्तर विधि अंगीकार प्रसंगात् आज्यभाग धर्मकर्मान्तर विद्यते तत् प्रकरण भेदः तत्रापि सुसंगतम्। न च वाच्यं गृहमेदीये चोदकात् आज्यभागयोर् इदानीम् उदाहरणे काचित् विप्रतिपत्ति प्रसक्ता गृहमेदीये चोदकाज्यभागयोर् विपरिवृत्तेः तत्प्रतिभिज्ञापनार्थं न वाक्यव्यापारापेक्षा इति न वाच्यं। वाक्यव्यापारापेक्षा तत्र नास्ति। तत्र चोदककल्पनात् प्रयोगे व उपदिष्टयोर् आज्यभागयोर् अन्वये सति कृप्तोपकार प्राकृत अंगनिराकांक्षस्य उपकार प्राकृत अंगनिराकांक्षस्य गृहमेधीय प्रयोग विधेः चोदकेन अंगप्राप्त्यनपेक्षितया चोदकलोपात् अपूर्वो गृहमेधीयो न तु दर्शपूर्णमास प्रकृतिका इति गृहमेधीयाधिकरणे सिद्धान्तितत्वात्। अनेन यत् धर्मकर्मान्तर विध्यङ्गीकार प्रसंगः अत्र निरस्यते। तस्माद् युक्तं स्वतन्त्रस्य यैव सौत्रामण्यादिर्विनियोगभेदेन अंगत्वम् अपि इति भावः। सौत्रामण्यां यत् सौत्रामणि बृहस्पतिसवादेर् अग्निचयन वाजपेयादि अंगत्ववत् उभयविधिबलात् उभयसिद्धेः अर्थात स्वतन्त्रस्यैव सौत्रामण्यादिर्विनियोगभेदेन अंगत्वम् अपि इति भावः। विनियोगभेदेन अंगत्वं स्वीकृतं यत्तु पूर्वमीमांसकैः समवाये चोदना संयोगस्य अर्थवत्वात् इति चतुर्थाध्यायिककरणे मासाग्निहोत्रवत् तस्य कर्मान्तरत्वं युक्तं तत् दर्शपूर्णमासाभ्याम् इष्ट्वा सोमेन यजेत इत्यत्र इष्टिसोमयोरिव अग्निं चित्वा इत्यादौ अपि स्वतन्त्रयोरेव कालार्थः संयोगः न त्वङ्गाङ्गी भावः इति पूर्वपक्ष आशङ्क्यायाः निरवकाशीकरणार्थं प्रौढिवादमात्रम्। यत् चतुर्थाध्याये अधिकरणे मासाग्निहोत्रस्य कर्मान्तरत्वम् उक्तम्। मासाग्निहोत्रवत् कर्मान्तरत्वं मासाग्निहोत्रं भवति उपसद्भिश्चरित्वा मासम् अग्निहोत्रं जुहोति। तत्र मासाग्निहोत्रवत् तस्य कर्मान्तरत्वम् उक्तम्। तत् दर्शपूर्णमासाभ्याम् इष्ट्वा सोमेन यजेत इत्यत्र इष्टिसोमयोरिव अग्निं चित्वा इत्यादौ अपि स्वातन्त्रयोरेव कालार्थः संयोगः न तु अंगाङ्गी भावः।
कालार्थः संयोगः स्वातन्त्र्ययोरेव अंगाङ्गिभावः अत्र न भवति, तेनैव अंगाङ्गिभावः कस्य दर्शमूर्णमास और सोम इत्यादीनाम् अंगाङ्गिभावः न भवति इति पूर्वपक्ष्या आशंक्या पूर्वपक्षेण एवम् आशंकितं तत्र निरवकाशीकरणार्थं प्रौढिवादमात्रम्। पूर्वपक्षस्य आशंकायाः अत्र अवकाशः अपि नास्ति, निरवकाशकरणार्थं तत् प्रौढिवादमात्रम्। प्रौढिवादमात्रं नाम केवलं प्रतिज्ञामात्रं, नाति प्रौढि। अतएव गुरुणा विवरणे स्वतन्त्रस्यैव सौत्रामण्यादैर अग्निचयनादिकं प्रत्यङ्गम् इत्युक्तम् अलम विस्तरेण। गुरुणा विवरणे अतएव गुरुणा, अत्र गुरु इति पदेन मन्ये श्रीकण्ठाचार्यः अभिप्रेतम्। स्वातन्त्र्यस्यैव सौत्रामण्यादेः अग्निचयनादिकं प्रत्यङ्गत्वम् उक्तम् इति अलम विस्तरेण। तो पृथक पृथक एव वर्तते। एवं च संस्कारस्मृतिबलात् चित्तसंस्कारत्वेन अवगतानामपि कर्मणाम् आधानस्य अग्निसंस्कार इव तावत् मात्रे विश्रान्त्यभावात् अभावात् तद्वारा ज्ञानसाधनत्वस्य यज्ञादिश्रुत्या अवगतेः यावत् ज्ञानोदयम् अनुष्ठेयानि तदर्थानि कर्माणि। तत्र जिजीविषेत् शतगुंसमाः इति किं वर्तते, कुर्वन्नेवेह कर्माणि जिजीविषेत् शतं समाः। तो यावत् ज्ञानम् उत्पद्यते अभी शतवर्षानन्तरम् उत्पद्यते तावत् कर्मानुष्ठानं करणीयमेव। ब्रह्मज्ञानं विना ये एक तुलसीदास महाभागस्य एका सूक्तिः वर्तते, यः तत्त्वज्ञानं विना एव कर्मणां संन्यासं करोति सांजसैव निरयं याति। ये किं वर्तते रामसलाही जी? तत्त्वज्ञानं विना एव ये कर्मणां न्यासं करोति स निरयं यान्ति। जी जी, निरयं याति। जी जी जी, ज्ञान उपजो नहीं कि ईदृशः कश्चित् अस्य कर्म दिए छटकाए। जी जी, यहापि एवमेव सिद्धान्तितं। यावत् कर्म यावत् को वर्तते यावत् तदर्थानि कर्माणि। अतएव गुरुणा विवरणे स्वतन्त्रस्यैव सौत्रामण्यादैर अग्निचयनादिकं प्रत्यङ्गत्वम् उक्तम् इति अलम विस्तरेण। एवं च सौत्रामण्यादेः सौत्रामणि बृहस्पतिसवादेः अग्निचयन वाजपेयादि अंगत्ववत् उभय विधिबलात् उभय सिद्धेः। अत इति सौत्रामण्यादेर अग्निचयनादिकं प्रत्यङ्गत्वम् अलम विस्तरेण। एवं च संस्कार स्मृतिबलात् चित्तसंस्कारत्वेन अवगतानामपि कर्मणाम् आधानस्य अग्निसंस्कार इव तावन्मात्रे विश्रान्त्यभावात् तद्वारा ज्ञान साधनत्वस्य यज्ञादिश्रुत्यावगते यावत् ज्ञानोदयम् अनुष्ठेयानि तदर्थानि कर्माणि। अत्र अनेन कर्मणाम् अनुष्ठान प्रयोजनं ज्ञानोदयः और कर्मणाम् अनुष्ठेयत्वं ज्ञानस्य साधनत्वेन इति एकस्मिन् एव वाक्ये प्रस्तुतम्। न तु विविदिषोर उदयरूपो प्रत्यक प्रावण्येन चित्तशुद्ध्यवगमे सति त्यक्तव्यानि इत्याशयेनाह। अतः तो ब्राह्मणाः विविदिषन्ति इति वाक्ये विविदिषा पदं वर्तते। यज्ञेन तपसा अनाशकेन तु केवलं विविदिषन्ति एव ब्राह्मणाः। कथम्?
तमेतं वेदानुवचनेन ब्राह्मणा विविदिशन्ति। विविदिशा भवति ज्ञातुम् इच्छा, वेत्तुम् इच्छा वा? विदिशा वेद विविदिशा अत्र अस्मिन् विदिलिरि ज्ञाने वेत्तुमिच्छा विदज्ञाने जी विदज्ञाने वेत्तुमिच्छा विदज्ञाने सन सनंत तो विविदिशा। तर्हि विविदिशा मात्रं यदि पुरस्कृत्य न तु विविदिशोदय रूप प्रत्यक् प्रावण्येन चित्तशुद्ध्यवगमे सति त्यक्तव्यानीत्याशयेन अत आह। तो कर्मणाम् अनुष्ठेयत्वं तेषां मते श्रीकंठाचार्य मते और श्रीकंठाचार्य मतम एव तेषां मतम्। अपय्य दीक्षित मते तत्र विविदिशायाः उदयरूप प्रत्यक् प्रावण्येन चित्तशुद्ध्यवगमे सति त्यक्तव्यानि इत्याशयेन। तत्र कर्मणां त्यागः नास्ति। यज्ञादिश्रुत्या ज्ञानफल संयुक्ता दीयते ज्ञानं तावदनुष्ठेयानि कर्माणि। यावत् ज्ञानं यज्ञादिश्रुत्या, यज्ञादिश्रुतिः यज्ञेन तपसा अनाशकेन, अत इति अतो यावद् उत्पद्यते ज्ञानं तावदनुष्ठेयानि कर्मणि न कर्माणि वा तावदनुष्ठेयानि कर्माणि इति राद्धान्तितं सिद्धान्त। अत्र वादिना तत्र कश्चित् प्रत्यवस्थितः ननु विविदिशन्ति इति श्रवणात् कर्मणां ज्ञानेच्छा समुदयपर्यन्तम् अनुष्ठानम् इति चेत् न सारमेतत्। विविदिशन्ति श्रवणात् कर्मणां ज्ञान इच्छा समुदयपर्यन्तम् अनुष्ठानम्। अत्र विविदिशोरपि अस्माकं पक्षे सिद्धान्ते अद्वैत सिद्धान्ते विविदिषुः अपि कर्मसु श्रुतिबलेन अपि कर्मसु नियोजयितुं न शक्यते। विविदिषु किमुत ज्ञानी कैमुत न्यायेन विविदिषोरपि ज्ञाने नियोज्यत्वं चोद्यत्वं न भवति। ज्ञानिनस्तु का कथा। विविदिशायाः उत्पत्त्यर्थं यदि चित्तशुद्धि द्वारा विविदिशा उत्पत्स्यति इति कृत्वा विविदिशावधिकं ज्ञानम् अनुष्ठेयं कर्मणाम् अनुष्ठानं विधेयम् इति वादिना यत् आक्षिप्तं तत् तस्य प्रसंगः श्वः विचारयिष्यामः। ओम धवलनलिनराजतचन्द्रमध्ये निषण्णं करधृतवरपाशं साभयं साङ्कुशं च अमृतवपशुमिन्दुक्षीरवर्णं त्रिनेत्रं प्रणमत सुरपन्त्यं मंशुसंवादयन्तं गलदमृतरसार्द्रं चन्द्रवग्न्यर्कनेत्रं स्वकरकलितमुद्रा वेदपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि। रामसलाई महाभागा जी संपदा अस्मिन् ये मया शुद्धं पठितम् अशुद्धं वा? नहीं सत्यमस्ति स्वामिवार। एकवारं भवता श्राव्यते।